वीक्षेमहि काञ्चीपुरे विपुलस्तनकलशगरिमपरवशितं विद्रुमसहचरदेहं विभ्रमसमवायसारसन्नाहम् कुरुविन्दगोत्रगात्रं कूलचरं कमपि नौमि कम्पायाः कूलं कशकुचकुम्भं कुसुमायुधवीर्यसारसंरम्भम् कुट्मलितकुचकिशोरैः कुर्वाणैः काञ्चिदेशसौहार्दं कुङ्कुमशोणैर्निचितं कुशलपथं शम्भुसुकृतसम्भारैः अङ्कितकचेन केनचित् अन्धं कर्णौषधेन कमलानाम् अन्तःपुरेण शम्भोः अलं क्रिया कापि कल्प्यते काञ्च्याम् पुररीकरोमि सन्ततम् ऊष्मलफालेन लालितं पुंसा उपकम्पमुचितखेलनम् उर्वीधरवंशसम्पदुन्मेषम् अङ्कुरितस्तनकोरकम् अङ्कालङ्कारमेकचूतपतेः आलोके महिकोमलम् आगमसल्लापसारयाथार्थ्यम् पुञ्जितकरुणमुदञ्चिता सिञ्जितमणिकाञ्चि किमपि काञ्चिपुरे मञ्जरितमृदुलहासं पिञ्जरतनुरुचि पिनाकिमूलधनम् लोलहृदयोऽस्मि शम्भोः लोचनयुगलेन लेह्यमानायां लालितपरमशिवायां लावण्यामृततरङ्गमालायाम् मधुकरसहचरचिकुरैः मदनागमसमयदीक्षितकटाक्षैः मण्डितकम्पातीरैः मङ्गलकन्दैर्ममास्तु सारूप्यम् वदनारविन्दवक्षो वामाङ्कतटीवशं वदीभूता पुरुषत्रितये त्रेधा पुरन्ध्रिरूपा त्वमेव कामाक्षि।